श्यामि देदस्यागो रसवान् रसवान् श्यामि श्यामि देदस्यागस्यामित्यग्निमग्निमिदस्यागस्यामित्यग्निमग्निमिदे अग्निमेवैवाग्निमेवैवाग्निमग्निमेव रसवन्तको रसवन्तमेवाग्निमग्निमेव रसवन्तम् रसवन्तको रसवन्तमेवैव रसवन्तग्रस्वेन स्वेन रसवन्तमेवैव रसवन्तग्रस्वेन रसवन्तग्रस्वेन स्वेन रसवन्तको रसवन्तग्रस्वेन भागधेयेन भागधेयेन स्वेन रसवन्तको रसवन्तग्रस्वेन भागधेयेन रसवन्तमिति स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेनोपभागधेयेन स्वेन स्वेन भागधेयेनोपभागधेयेन भागधेयेनोपधावति धावत्युपभागधेयेन भागधेयेनोपधावति भागधेयेनेति भागाधेयेन धावति धावत्युपधावति सधावत्युपधावति धावति सधावति धावति स एवैव सधावति धावति स एव एवैनमेव सद एवैनम् रसवन्तम् करोति करोति रसवन्तमेनमेनको रसवन्तम् करोति रसवन्तम् करोति रसवन्तको रसवन्तम् करोति रसवान् रसवान् करोति रसवन्तको रसवन्तम् करोति रसवान् करोति रसवान् रसवान् करोति करोति रसवान् एवैव रसवान् करोति करोति रसवान् एव ఒక రౌండ్ ఒక బిట్ రెండో బిట్ ఓం ఏవాగ్నిమగ్నిమేవైవాగ్నించనుతే జనుతేగ్నిమేవైవాగ్నించనుతే అగ్నించనుతే జనుతేగ్నిమగ్నించనుత ఉవాచో వాచ జనుతేగ్నిమగ్నించనుత ఉవాచ ఉవాచో వాచ జనుతే జనుత ఉవాచ హోవాచ జనుతే జనుత ఉవాచ ఉవాచ హోవాచో వాచ విశ్వామిత్రో विश्वामित्रो होवाचो वाचः विश्वामित्रः विश्वामित्रो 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 ददत् विश्वामित्रो विश्वामित्रो ददत् विश्वामित्रो ददत् विश्वामित्रो विश्वामित्रो ददिदत् विश्वामित्रो विश्वामित्रो ददित् विश्वामित्र इति विश्वामित्रः ददित् स इद ददित् सः स इदित् स ब्रह्मणा ब्रह्मणा स इदित् स ब्रह्मणा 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 स ब्रह्मणान्नमन्नम् ब्रह्मणा स ब्रह्मणान्नम् ब्रह्मणान्नमन्नम् ब्रह्मणा ब्रह्मणान्नयस्य यस्यान्नम् ब्रह्मणा ब्रह्मणान्नयस्य नयस्य यस्यान्नमन्नयस्यैदा एदा यस्यान्नमन्नयस्यैदा एदा यस्यैदा उपधीयान्ता उपधीयान्ता एदा यस्यैदा उपधीयान्ति उपधीयान्ता उपधीयान्ता एदा एदा उपधीयान्ता यदि उपधीयान्ता एदा एदा उपधीयान्ता यः उपधीयान्ता उपधीयान्ता उपधीयान्ता